नमो नमः सर्वेभ्यो। संस्कृतभारत्याः गीताप्रवेशस्य प्रथमभागस्य तृतीयपाठस्य एतत् तृतीयं चलच्चित्रमस्ति। प्रथमे चलच्चित्रे वयं किं दृष्टवन्तः? प्रथमे चलच्चित्रे श्रुत्वसन्धि श्रुत्वसन्धे श्रुत्वसन्धेः च अभ्यासं वयं कृतवन्तः। द्वितीये चलच्चित्रे वयम् अस्माभिः अ, ज- जष्ट्वसन्धेः चर्त्वसन्धेः अनन्तरं अनुनासिकसन्धेः अभ्यासः अस्माभिः कृतः। अधुना एतत् तृतीयं चलच्चित्रमस्ति। एतस्मिन् चलच्चित्रे वयं अनुस्वारसन्धेः परसवर्णसन्धेः अनन्तरं मूढागमसन्धेः अभ्यासम् अधुना वयं करिष्यामः। अ, किं भवति? अहं केटेगरीं मया कृता अस्ति। अनुनासिकसन्धेः वर्गीयव्यञ्जनात् परे यदि कोऽपि अनुनासिक अहं दर्शिकां दर्शयामि। प्रथमं अ, एकनिमिषम्। हा, पृष्ठक्रमाङ्कः अस्ति 37। हा, अनुस्वारसन्धिः बहु सुलभं सन्धिः अस्ति। वर्गीयव्यञ्जनात् परे यदि कोऽपि क्षम्यतां, म म अथवा न वर्णात् परे यदि कोऽपि वर्गीयव्यञ्जन आगच्छति चेत् मकार हलन्त म अथवा हलन्त नकारस्य स्थाने अनुस्वार योजनीयः। अनुस्वारः योजनीयः। तत्र अनुस्वारं लेखनीयमस्ति। पश्यतु अत्र संयोगजयः सं हलन्त स्थाने अनुस्वारः यद् अत्र लिखितमस्ति। अत्र सञ्जयः भवति। एतां पाण्डुपुत्राणाम् एतां म हलन्त अस्ति अत्र अनन्तरं प इति वर्गीयव्यञ्जनम् अस्ति। अतः म अथवा न परे यदि वर्गीयव्यञ्जन आगच्छति तत्र म हलन्त म अथवा हलन्त न स्थाने अनुस्वारं लेखनीयम्। एतेषु उदाहरणेषु पदान्तात् मकारात् परतः व्यञ्जनमस्ति। पदान्तात् हम्म, अत्र म अस्ति तत् पदान्त अस्ति। पदस्य अन्ते अस्ति अतः पदान्त अस्ति। पदान्तात् मकारात् परतः व्यञ्जन अस्ति, वर्गीयव्यञ्जन अस्ति। तत्र मकारस्य स्थाने अनुस्वारः आदेशः सम्पन्नः। एतस्मिन् उदाहरणे किं भवति? वासां योगसि। अत्र अपदान्त अस्ति। अं, वासांसि इति एकं पदमस्ति, अखण्डपदमस्ति। अतः परन्तु वासान् यदा पदं भवति तदा किं भवति? सन्धिः अपि भवति। न न स्थाने वासान् योगसि न स्थाने अनुस्वारः लेखनीयः। अतः सा उपरि अनुस्वारः आगच्छति। वासांसि आक्रम्स्यते आक्रम्स्यते बहु सुलभं सन्धिः अस्ति। एतयोः उदाहरणयोः अपदन्तात् मकारात् नकारात् वा परतः सकारः झल् सकारः अस्ति। झल् प्रत्याहारस्य वर्णः अस्ति, सकारः अस्ति। तत्र मकारस्य अथवा नकारस्य स्थाने अनुस्वारस्य आदेशः सम्पन्नः। अतः व्यञ्जने परे पदान्ते म्हणजे काय? जर पुढे व्यंजन असेल पदांतामध्ये, जर पुढे व्यंजन असेल स्थितस्य मकारस्य म्हणजे जो मकार आलेला आहे तस्य अनुस्वारः भवति। नवङ्गणानां वर्जयित्वा अत्र अनुनासिकः अस्य अनुनासिकान् त्यजयतु। अत्र अनुनासिकस्य विहाय वर्गीयव्यञ्जनेषु अथवा श ष सहेषु च झलि परेषु अपदान्ते स्थितस्य नकारस्य मकारस्य वा च अनुस्वारः भवति। संक्षिप्तेन वयं किं स्मरणे स्थापयामः? यदि म अथवा न वर्णात् अनन्तरं यदि वर्गीयव्यञ्जनम् आगच्छति चेत् तत्र म हलन्त म अथवा हलन्त न स्थाने अनुस्वारः लेखनीयम् अस्माभिः। महतीं चमुं महतीं तिम् उपरि अनुस्वारः गच्छति। बहु सुलभं सन्धिः अस्ति। अनन्तरं वयं परसवर्णसन्धिः पश्यामः। परसवर्णं पर वर्णस्य सवर्णस्य आदेशः भवति। अतः इति अतः एषः परसवर्णसन्धिः अस्ति। पश्यामः किं भवति अत्र। अत्र अपदान्त पश्यतु अत्र अं योग किन्त् कीतः अत्र अपदान्त अनुस्वर अस्ति। अङ्कित इति एकम् अखण्डपदमस्ति। अम् अपदान्त अत्र अनुस्वार
पदान्ते नास्ति, अपदान्ते अस्ति। म्हणजे पदस्य अन्ते अनुस्वारः नास्ति, अत्र पदस्य मध्यभागे अनुस्वारः अस्ति। अतः एषः अपदान्त अनुस्वारः। अपदान्त अनुस्वार अनुस्वारात् अनन्तरं यदि वर्गीयव्यञ्जनम् आगच्छति चेत् अत्र अम् अस्ति, योगकीत् भवति। अम् इति अपदान्त अनुस्वारः अस्ति, पदस्य अन्ते नास्ति, पदस्य मध्यभागे अस्ति। अनन्तरं किं भवति, क इति वर्गीयव्यञ्जनम् आगच्छति। अत्र किं करणीयम्, योग क, अनुस्वार योग क भवति। अत्र क वर्गस्य, परसवर्णस्य, म्हणजे परवर्ग परवर्ण यः अस्ति, क वर्गस्य अनुनासिकस्य आदेशः भवति। अतः क वर्गस्य अनुनासिक किम् अस्ति, क ख ग घ ङ, अथवा अतः ङ इति क वर्गस्य अनुनासिक अस्ति, तस्य आदेशः अनुस्वारस्थाने भवति। अतः अत्र ङ आगच्छति आणि अतः रूपं भवति अङ्कितः। अत्र पश्यतु, भूम् योगजते, भू योग अनुस्वार अस्ति, अनन्तरं ज इति वर्गे व्यञ्जनम् अस्ति, ज वर्गस्य ज इति परवर्ण अपि अस्ति। ज वर्गस्य अनुनासिक किं, ञ, अतः ञ अनुस्वारस्थाने ञ इति आदेशः भवति, अतः भुञ्जते। आविकं योगपेन, अत्र आविकम्, अत्र अनुस्वार अस्ति, अनन्तरं वर्ण अस्ति, वर्गस्य अनुस्वारं किं, म, अतः मकारस्य आदेशः सम्पन्नः। अत्र अत्र अविकम्पेन। एतेषु उदाहरणेषु अपदान्तात् अनुस्वारात् परतः वर्गीयव्यञ्जनानि सन्ति। तस्मात् परे अनुस्वारस्य स्थाने तद्वर्गस्य परवर्णस्य सवर्णस्य आदेशः भवति, अथवा पञ्चमवर्णस्य आदेशः भवति। पवर्गस्य आदेशः भवति, अनुनासिकस्य आदेशः भवति, च वर्गस्य अनुनासिकस्य आदेशः भवति। अतः परवर्ण यः परवर्ण अस्ति, तस्य अनुनासिकस्य अथवा तस्य सवर्णस्य आदेशः भवति, अतः इति परसवर्णसन्धिः। यदि अपदान्त अनुस्वार अस्ति चेत् सन्धि नित्यः करणीयः। यदि अपदान्त अनुस्वार अस्ति, यदि पदान्त अनुस्वार अस्ति, तर्हि किं करणीयं, पश्यामः। पश्यतु, अत्र अत्र किं भवति, अङ्कित, भुञ्जते, मुञ्चित, लुण्ठति, अविकम्पेन इति एकं पदं भवति। अत्र अनुस्वारः अपदान्तस्थाने अस्ति, पदस्य अन्ते नास्ति, किन्तु अत्र किं भवति, पश्यतु, शुभं योग करोति, शुभम् इति एकं पदमस्ति, करोति इति अन्यपदमस्ति। अतः शुभं पदे अनुस्वार पदान्ते अस्ति, पदस्य अन्ते अस्ति। यदि पदान्त अनुस्वार अस्ति, अनन्तरं यदि वर्गीयव्यञ्जनम् आगच्छति, तर्हि तद्वर्गीयव्यञ्जनस्य अनुनासिकस्य आदेशः भवति। नियमः तु समानः एव, किन्तु एषः सन्धि नित्यसन्धिः न नास्ति, एषः वैकल्पिकसन्धिः अस्ति। नियमः समानः, परसवर्णसन्धेः नियमः समानः। यदि अनुस्वारात् अनन्तरं यदि वर्गीयव्यञ्जनम् आगच्छति, तत् वर्गीयव्यञ्जनस्य अनुनासिकस्य आदेशः वयं प्राप्नुमः इति नियमः तु समानः, किन्तु यदि अनुस्वारः अपदान्ते अस्ति, अपदान्त अनुस्वारः अस्ति चेत् सन्धि नित्यकरणीयः। किन्तु यदि अपदान्त अनुस्वारः अस्ति तर्हि क्षम्यतां, यदि पदान्त अनुस्वारः अस्ति तर्हि सन्धि वैकल्पिक रूपेण भवति। सन्धि कर्तुमपि शक्यन्ते, सन्धि न कर्तुमपि शक्यन्ते। अनन्तरं समानेव पश्यतु, अत्र ऋषिकेशं योग तदा, ऋषिकेश योग त अस्ति परे, अतः त वर्गस्य परसवर्ण अनुनासिक किं, न, ऋषिकेशं, अतः ऋषिकेशं तदा अथवा ऋषिकेशं तदा, तथैव अपि स्थापितुं वयं शक्नुमः। केवलं स्मरणे स्थापयतु, अपदान्त अनुस्वार अस्ति चेत् परसवर्णः सन्धिः नित्यकरणीयः। पदान्त अनुस्वार अस्ति चेत् वैकल्पिकरूपेण परसवर्णसन्धिः भवति। एतेषु उदाहरणेषु पदान्तात् अनुस्वारात् परतः वर्गीयव्यञ्जनम् अस्ति, तस्मिन् परे अनुस्वारस्य स्थाने तद्वर्गस्य पञ्चमः वर्णः आदेशः विकल्पेन सम्पन्नः, वैकल्पिकसन्धिः अस्ति। अनन्तरं तृतीयनियमः अस्ति, एतानि उदाहरणानि परिशीलत। संयोग यम्, अत्रापि किं भवति, अत्र पदान्त अनुस्वारः अस्ति,
हा अपदान्त अनुस्वार अस्ति तदनन्तरं किम् आगच्छति य इति आगच्छति। य इति वर्ण अस्ति तस्य किं भवति एषः अपि वैकल्पिकसन्धिः अस्ति। केवलम् अपदान्त अनुस्वार अस्ति चेत् नित्यसन्धिः करणीयः। पदान्त अनुस्वार अस्ति चेत् विकल्पेन करणीयः। अत्र किं भवति पदान्तात् अनुस्वारात् परतः यदि य व ल इत्येते वर्णाः सन्ति तत्र अनुस्वारस्य स्थाने अनुनासिक युक्त अनुस्वार य अनुनासिक युक्त व अनुनासिक युक्त ल इत्यादेशः विकल्पेन सम्पन्नः। एषः अपि वैकल्पिकसन्धिः अस्ति। अत्र पश्यतु संयोगयमः अत्र स उपरि अनुस्वार अपि अस्ति अनुनासिक अपि आगच्छति। अत्र अतः संयमः अपि वक्तुं शक्नुमः संयमः अपि वक्तुं शक्नुमः। संयोगलाभः स उपरि अनुस्वारस्य अपि अस्ति अनुनासिक अपि अस्ति अतः संलापः अपि वक्तुं शक्नुमः संलापः अपि वक्तुं शक्नुमः। एषः तृतीयनियमः अस्ति। चतुर्थनियमं वयं पश्यामः। किमस्ति चतुर्थं नियम तवर्गात् परतः यदि लकारः अस्ति तवर्गस्य वर्णात् परतः यदि लकार अस्ति तत्र तवर्गस्य वर्णः के सन्ति त थ द ध। अनन्तरं यदि ल आगच्छति ल अस्ति तत्र तत्र किं भवति अनुनासिक युक्त अनुस्वार ल इत्यादेशः सम्पन्नः। श्रद्धावान् लभते श्रद्धावान् न अस्ति न वर्गस्य वर्णः अस्ति अनन्तरं किम् आगच्छति ल आगच्छति अतः न स्थाने किं भवति अनुस्वार तत्र तिष्ठति अनुनासिक अपि आगच्छति तत्र न स्थाने ल इति आदेशः वयं प्राप्तवन्तः। अतः रूपं भवति श्रद्धावान् लभते लस्य द्वित्वं भवति। अतः ब्रह्मभुवनात् लोकाः अत्रापि ब्रह्मभुवनात् इति त अस्ति त अनन्तरं ल अस्ति अतः त स्थाने ल आगच्छति ब्रह्मभुवनान् लोकाः। अतः अनुस्वारस्य वर्गीयव्यञ्जने परे अनुस्वार जेव्हा पहिल्यांदा असेल आणि जेव्हा त्याच्यानंतर वर्गीय व्यंजन असेल वर्गीयव्यञ्जनस्य यय ययि यय इति प्रत्ययः अस्ति यय प्रत्ययः तस्य सप्तमी एकवचनम् अत्र अस्ति। वर्गीयव्यञ्जने अपि अस्ति चेत् तद्वर्गस्य पञ्चमवर्णस्य आदेशः भवति पदान्ते स्थितस्य अनुस्वारस्य तु विकल्पेन। यदि अनुस्वार पदान्ते अस्ति तत्र वैकल्पिकसन्धिः भवति। यदि अपदान्त अनुस्वार अस्ति सन्धि नित्य भवति। यवलेषु परेषु यवल श इति वर्गस्य इति वर्णः यदि परे अस्ति अनुस्वारस्य परे अस्ति तर्हि अनुनासिकस्य अपि आदेशः भवति। तत्र तवर्ग चतुर्थनियमः अस्ति तवर्गस्य लकारः परे लकारादेशः भवति। सम्यक् तत्र यदि नकारः तस्य अनुनासिक लकारो भवति एषः अस्ति परसवर्णसन्धिः। अनन्तरं वयं मूढागमसन्धिः पश्यामः। एषा एकमेव सन्धिः अस्ति यत्र आगमः भवति। अन्येषु सर्वेषु सन्धेषु वयम् आदेशः प्राप्नुमः किन्तु एषः एकमेव सन्धिः अस्ति तत्र तत्र आगमः भवति। अतः एषः विशेषसन्धिः अस्ति। अत्र किं भवति पदे यदि ह्रस्वस्वर अस्ति अनन्तरं यदि ङ ण न म इति क्षम्यतां म वयं पश्यामः परसवर्णसन्धौ अत्र ङ ण न इति वर्णाः यदि ह्रस्वस्वरात् परतः अस्ति अत्र पश्यतु प्रत्यङ्गयोग आत्मा यत्र अत्र ङ अस्ति किन्तु वर्णात् पूर्वं किमस्ति त्य अस्ति अ अस्ति त्य मध्ये अ अस्ति अतः ह्रस्व अकारात् अथवा ह्रस्व स्वरात् परतः यदि ङ अस्ति अनन्तरं यदि कोऽपि स्वर आगच्छति कोऽपि स्वर आगच्छति अत्र अस्ति तत्र किं भवति तत्र अनुनासिकस्य तस्य अनुनासिकस्य द्वित्वं भवति अन्य
अनुनासिकस्य आगमः भवति। हा, अत्र आदेश न भवति, अत्र आगमः भवति। आदेशः प्रथमवर्णः रिप्लेस् करोति, किन्तु आगम किम्, अन्य एक आगमः मित्रवत् अस्ति, आदेशः शत्रुवत् अस्ति। अतः प्रत्यङ्ग प्रत्यङ्गात्मा अथवा स्य द्वित्व भवति। पश्यतु, अत्र तपस्विन् योग एहि, तपस्विन् न अस्ति, न इति अनुनासिक अस्ति, अनन्तरम् ए आगच्छति, न कथमस्ति, ह्रस्व इ, अनन्तरं स्वी मध्ये इ अस्ति, ह्रस्व इ, अनन्तरं न आगच्छति। ह्रस्वस्वरात् परतः यदि न आगच्छति, अनन्तरं कोऽपि स्वर आगच्छति, ए इति स्वर अस्ति, तत्र तत् न वर्णस्य द्वित्व भवति, द्विवारम् आगच्छति। अतः नियमः कः अस्ति, अत्र ह्रस्वात् परतः बहु विशेष महत्वपूर्णमस्ति, ह्रस्वस्वरात् परतः यदि न न न वर्णाः सन्ति, तेभ्यः परतः तदनन्तरं यदि स्वराः अस्ति, स्वराः सन्ति, तत्र ण ण न इत्येते आगमाः सम्पन्नाः अथवा तस्य द्वित्वं भवति। अतः ह्रस्वात् परतः यः मकारः नकारः नकारः च अस्ति, तदन्तात् पदात् स्वरे परे अस्ति, तदनन्तरं यदि स्वरः आगच्छति, तस्मात् पूर्वं क्रमात् यदि ङ ण न इत्येते आगमाः भवन्ति। संक्षेपेण वयं वक्तुं शक्नुमः, ङ न न वर्णस्य द्वित्वं भवति। एषः अस्ति मूढागमः। बहु आगमस्य कृते एकः एव सन्धिः अस्ति। अनन्तरं पूर्वसवर्ण वयम् अनन्तरं पश्यामः। अहं स्टाप् शेर् करोमि। एवं प्रकारेण वयं किं दृष्टवन्तः, वयम् अनुस्वारसन्धिः सन्धिं दृष्टवन्तः, वयं परसवर्णसन्धिं दृष्टवन्तः, अनन्तरं वयं मूढागमं दृष्टवन्तः। अनुस्वार पुनस्मरणार्थं केवलं वदामि, अनुस्वारसन्धेः सन्धौ किं भवति, यदि मकार अथवा नकारात् परतः यदि वर्गीयव्यञ्जन आगच्छति, वर्गीयव्यञ्जन अथवा श श स ह यदि आगच्छति, तत्र अनुस्वारस्य स्थाने तस्य हलन्त नकारस्य स्थाने तत्र अनुस्वार आगच्छति इति अनुस्वारः सन्ति। अनन्तरं परसवर्णसन्धि, यदि अपदान्त अनुस्वार अस्ति, तदनन्तरं वर्गीयव्यञ्जन आगच्छति, तत्र तस्य वर्गीयव्यञ्जनस्य अनुनासिकस्य आदेशः भवति। यदि अपदान्त अनुस्वार अस्ति तर्हि परसवर्णसन्धि नित्य भवति, यदि पदान्त अनुस्वार अस्ति तत्र विकल्पेन भवति। पदान्त अनुस्वारात् अनन्तरम् अपि वर्गीयव्यञ्जनम् आगच्छति चेत् तस्य वर्गीयव्यञ्जनस्य परवर्णस्य अनुनासिकस्य आदेशः भवति, अतः परसवर्णसन्धि। परवर्णस्य सवर्णस्य आदेशः, अतः परसवर्णसन्धि। पदान्त अनुस्वार अस्ति चेत् विकल्पेन भवति, अपदान्त अनुस्वार अस्ति चेत् नित्यं भवति। अस्तु, अनन्तरं वयं मूढागमः अपश्यन् दृष्टवन्तः। मूढागम एकमेव सन्धिः अस्ति यत्र आगमः अस्ति, आदेशः नास्ति। यदि ह्रस्व स्वरात् पर अनन्तरं यदि न न न अस्ति, तदनन्तरं कोऽपि स्वरः अस्ति, तत्र तस्य न न नस्य द्वित्वं भवति, आगमः भवति इति मूढागमसन्धिः अस्ति। अग्रिमे चलचित्रे वयं पूर्वसवर्णसन्धिं, चत्वसन्धिं, तत्त्वसन्धिं, यवलोपसन्धिं वयं द्रक्ष्यामः। धन्यवादः।